श्रीदुर्गादेव्यै नमः। सिद्धकुञ्जिकास्तोत्रम्। शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवी देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती। मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वल हं सं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि। नमः कैटभहारिण्यै नमस्ते महिषार्दिनि। नमस्ते शुम्भहन्त्यै च निशुम्भासुरघातिनि। जाग्रतम् हि महादेवी जपम् सिद्धम् कुरुष्व मे। ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका। क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी। विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जटे पत्नी। वां वीं वूं वागधीश्वरी। क्रां क्रीं क्रूं कालिका देवी। शां शीं शूं मे शुभम् कुरु। हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी। भ्रां ह्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दूं ऐं ह्रीं हं क्षं। धिजाग्रं धिजाग्रं त्रोटय त्रोटय। दीप्तं कुरु कुरु स्वाहा। पां पीं पूं पार्वती पूर्णा। खां खीं खूं खेचरी तथा। सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे। इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे। अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनाम् सप्तशतीम् पठेत् न तस्य जायते सिद्धि ररण्ये रोदनम् यथा। शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवी देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती। मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ
ऐं ह्रीं